नम्रीभूय कृताञ्जलिप्रकटितप्रेमप्रसन्नानने मन्दं गच्छति सन्निधौ सविनयात् सोत्कण्ठमोघत्रये नानामन्त्रगणं तदर्थमखिलं तत्साधनं तत्फलं व्याचक्षाणमुदग्रकान्तिकलये यत्किञ्चिदाद्यं महः तव दहनसदृक्षैः ईक्षणैरेव चक्षुः निखिलपशुजनानां भीषयद्भीषणास्यम् कृतवसति परेश प्रेयसि द्वारि नित्यं शरभमिथुनमुच्चैः भक्तियुक्तो नतोऽस्मि कल्पान्ते सहसैकदा समुदितानेकार्कतुल्यप्रभां रत्नस्तम्भनिबद्धकाञ्चनगुणस्फूर्जद्वितानोत्तमां कर्पूरागरुगर्भवर्तिकलिका प्राप्तप्रदीपावलीं श्रीचक्राकृतिमुल्लसन्मणिगणां वन्दामहे वेदिकाम् स्वस्थानस्थितदेवता गणवृते बिन्दौ मुदा स्थापितं नानारत्नविराजिहेमविलसत्कान्तिच्छटादुर्दिनम् चञ्चत्कौसुमतूलिकासनयुतं कामेश्वराधिष्ठितं नित्यानन्दनिदानमम्बसततं वन्दे च सिंहासनम् वदद्भिरभितो मुदा जय जयेति वृन्दारकैः कृताञ्जलिपरम्परा विदधति कृतार्थादृशा अमन्दमणिमण्डलीखचितहेमसिंहासनं सखीजनसमावृतं समधितिष्ठदाक्षायणी कर्पूरादिकवस्तुजातमखिलं सौवर्णभृङ्गारकं ताम्बूलस्य करण्डकं मणिमयं चैलाञ्चलन्दर्पणम् विस्फूर्जन्मणिपादुके च दधतीः सिंहासनस्याभितः तिष्ठन्तीः परिचारिकास्तव सदा वन्दामहे सुन्दरी त्वदमलवपुरुद्यत्कान्तिकल्लोलजालैः स्फुटमिव दधतीभिः बाहुविक्षेपलीलां मुहुरपि च विधूते चामरग्राहिणीभिः सितकरकरशुभ्रे चामरे चालयामि प्रान्तस्फुरद्विमलमौक्तिकगुच्छजालं चञ्चन्महामणिविचित्रितहेमदण्डम् उद्यत्सहस्रकरमण्डलचारुहेमच्छत्रं महेशमहिले विनिवेशयामि उद्यत्तावकदेहकान्तिपटली सिन्दूरपूरप्रभा शोणीभूतमुदग्रलोहितमणिच्छेदानुकारिच्छवी दूरादादरनिर्मिताञ्जलिपुटैः आलोक्यमानं सुरव्यूहैः काञ्चनमातपत्रमतुलं वन्दामहे सुन्दरम् सन्तुष्टां परमामृतेन विलसत्कामेश्वराङ्कस्थितां पुष्पौघैरभिपूजितां भगवतीं त्वां वन्दमानामुदा
भूर्जत्तावकदेहरश्मिकलना प्राप्तस्वरूपाभिधाः श्रीचक्रावरणस्थिताः सविनयं वन्दामहे देवताः।